Shri Gurucharanam, Srimannarayaneeyam, Dashaka 11, Hiranyakshasya Hiranyakashipoh च उत्पत्तिः। वृत्तम् उपजाति। क्रमेण सर्गे परिवर्धमाने कदापि दिव्यासनकादयस्ते भवद्विलोकाय विकुण्ठलोकं प्रपेदिरे मारुतमन्दिरेश। मनोज्ञनैः श्रेयसकाननाद्यैः अनेकवापी मणिमन्दिरैश्च अनोपमं तं भवतो निकेतं मुनीश्वराः प्रापुरतीतकक्ष्याः। भवद्दिदृक्षून् भवनं विवृक्षून् द्वास्तौ जयस्तान् विजयोऽप्यरुन्धां तेषां च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन्। वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवां दैत्यगतिं भजेतम् इति प्रशप्तौ भवदाश्रितौ तौ हरिस्मृतिर्नोऽस्त्विति नेमतुस्तान्। तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष। खगेश्वरां सार्पितचारुबाहुः आनन्दयंस्तानभिराममूर्त्या प्रसाद्य गीर्भिस्तुवतो मुनीन्द्रान् अनन्यनाथावत पार्षदौ तौ। संरम्भयोगेन भवैस्त्रिभिर्माम् उपेतम् इत्यात कृपं न्यगादीः। त्वदीयभृत्यावत काश्यपाथौ सुरारिवीरा उदितौ दितौ द्वौ सन्ध्यासमुत्पादनकष्टचेष्टौ यमौ च लोकस्य यमाविवान्यौ। हिरण्यपूर्वः कशिपुः किलैकः परो हिरण्याक्ष इति प्रतीतः। उभौ भवन्नाथमशेषलोकं रुषान्यरुन्धां निजवासनान्धौ। तयोर्हिरण्याक्षमहासुरेन्द्रो रणाय धावन्ननवाप्तवैरी भवत्प्रियां क्ष्मां सलिले निमज्य चचारगर्वात् विनदन् गदावान्। ततो जलेशात् सदृशं भवन्तं निशम्य बभ्राम गवेषयंस्त्वां।